हरि ओम। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधारौ मूर्तये ब्रह्मणे नमः। मूर्तये ब्रह्मणे नमः। ओम नमः सूर्याय। अत्र स्नातकोत्तर ज्योतिषगणितस्य पाठ्यक्रमेऽस्मिन् भवतां समेषां स्वागतम् अत्र विधीयते। इदानीं ज्योतिषगणितस्य पाठ्यक्रमे यः खलु पाठः निर्धारितः वर्तते सिद्धान्ततत्त्वविवेकान्तर्गत प्राकृतिकोत्पातः। आङ्ग्लभाषायाम् एतस्य तावत् प्रयोगः अस्माभिः नेचुरल् डिजास्टर् इति पदेन क्रियते। भवन्तः पश्यन्तु, अस्मिन् एकादशे पाठे प्राकृतिकोत्पातस्य यद् वैशिष्ट्यं वर्तते, यत् स्वरूपं वर्तते, केन प्रकारेण एतस्य ज्ञानम् अस्माभिः कर्तुं शक्यते, वा कानि लक्षणानि एतादृशानि सन्ति येषां ज्ञानं ज्योतिषशास्त्राधारेण कर्तुं शक्यते, एतस्य प्रायः एतादृशानां समेषामपि विषयाणां सङ्ग्रहः आचार्य कमलाकरेण सिद्धान्ततत्त्वविवेकान्तर्गते कृतः वर्तते। अस्य पाठस्य तावत् के उद्देश्याः सन्ति, कथम् एतस्य पाठस्य अध्ययनम् अस्माभिः कर्तव्यं, को लाभः भवति इति, कः लक्ष्यः भवति इति, एतस्य यदि गणना अस्माभिः क्रियते तावत् प्रमुखरूपेण प्राकृतिकोत्पातज्ञाने वयं सर्वेपि दक्षाः भविष्यन्ति। अयं खलु प्रथमः उद्देश्यः तावत् भवति। यः द्वितीयः उद्देश्यः भवति, शोधावसरे प्राकृतिकोत्पातज्ञाने च कुशलः भविष्यति। भवन्तः सर्वेपि अल्पव्ययेन ग्रहगोचराधारेण उत्पातज्ञाने दक्षः भविष्यति। अपरः यः उद्देश्यः वर्तते तद्वर्तते प्राकृतिकोत्पातसम्बन्धितानां विविधमतानां स्फुटीकरणे सहायकः भविष्यति। अनेन प्रकारेण यदि अस्माभिः प्राकृतिकोत्पात इति विषयम् अधिकृत्य विचार्यते तावत् सर्वप्रथमम् उत्पद्यते यत् प्रकृतिपदेन किं तावत् अवगम्यते। कथं प्राकृतिकोत्पातः उत्पद्यते। आचार्येण बल्लालसेनेन अद्भुतसागरे अत्र प्रकृतेः भवः प्राकृतिकः। एवञ्च आचार्य बल्लालसेन अद्भुतसागरे प्रतिपादितं लक्षणं यत् प्रकृतेरन्नत्वमुत्पातः प्राकृतिकोत्पातः प्राकृतिकापद वा इति उच्यते। यदि अस्माभिः विचार्यते यत् प्रकृतिः कीदृशी वर्तते अथवा प्रकृतिः किमिति, तर्हि एतस्य स्वरूपं भवति। सर्वप्रथमम् अस्माभिः परिगण्यते प्रकृतौ भूमिः। भूमेः कीदृशं स्वरूपं भवति, कथम् एतस्य केन्द्रं निर्धारितं वर्तते, भूमौ कीदृशाः आपद आगच्छन्ति वा आपदानां प्रभावः भूमौ कीदृशं भवति, एतादृशानां समेषामपि विषयाणां ज्ञानम् अस्माभिः प्राकृतिकोत्पाते कर्तुं शक्यते। यः द्वितीयः स भवति तद्भवति जलमिति। अर्थात् जलेपि तावत् आपद आगच्छति, जले कीदृशः उत्पातः भवति, तस्य फलं कथं भवति, केन प्रकारेण तस्य संरक्षणं, तस्य उपयोगः वा कर्तुं शक्यते, एतस्य ज्ञानं जले भवति। अनेन क्रमेण वायौ अर्थात् वायुः कीदृशः प्रचलति, कीदृशं स्वरूपं तस्य वर्तते, अथवा कः वायुः काम् अभिलक्ष्य कीदृशी आपदस्थितिः वा द्योतयति, एतस्य ज्ञानं वायुना अस्माभिः कर्तुं शक्यते। अन्यः यः वर्तते स तु आकाशः। आसमन्तात् काशते प्रकाशते इति आकाश इति व्युत्पत्त्या
अपरिमिते गगनमण्डले आकाशे वा यानि पिण्डानि अस्माकं ज्योतिषशास्त्रस्य गच्छन्ति तेषां वशात् आकाशवशाच्च यद् वैशिष्ट्यम् उत्पद्यते यत् किमपि वैशिष्ट्यम् अस्माभिः दृश्यते एतादृशानां समेषां विषयाणाम् अपि ज्ञानं प्रकृतौ कर्तुं शक्यते। यः खलु आकाशः यथा भवति तथैव अग्निः अपि भवति, अर्थात् पंचभूतात्मकः यः पदार्थः भवति तावत् पंचभूतात्मकः यः विषयः भवति स एव प्रकृतिपदेन अस्माभिः विविच्यते। तावत् अग्निना कीदृशं प्रभावं जगति उत्पद्यते, कीदृशः प्रभावः तावत् स्मासु भवति, कीदृशः प्रभावः तावत् मानवेषु वा भवति, एतस्य ज्ञानम् अस्माभिः कर्तुं शक्यते। तत्र प्रकृतिपदस्य व्याख्यानं बल्लालसेन मन्ये तावत् समुचितम् एव कृतमिति। तैः उक्तं यत् तत्र स्वकालिक कपिसवर्णरश्मयोगिन्य गणितागत प्रमाणोपायादि स्थान योगित्वात् खण्डलवत्व चिह्नादिका प्रकृतिः। अनेन प्रकारेण बहूनां संग्रहः तत्र प्रकृतौ अस्माभिः कर्तुं शक्यते। यदि प्राकृतिकोत्पातस्य परिचयः उपस्थाप्यते तस्मिन् प्रसंगे प्राकृतिकापदानां यानि कारणानि लक्षणानि च अस्माकं सिद्धान्ते संहितास्कन्धे वा परिगृहीतानि सन्ति तेषां समेषामपि चर्चा अत्र मया क्रियते। आचार्यवराहमिहिरेण उत्पातस्य ग्रहणं तत्र संहितामे अयामेव कृतं वर्तते। संहितासु बहुविध उत्पातानां संग्रहः कृतः वर्तते। एवमेव अस्माकं कमलाकरेण आचार्येण सिद्धान्त तत्त्वविवेके एतस्य विषयस्य चर्चा मन्ये तावत् सम्यक्तया कृता वर्तते। आचार्यवीरे वराहमिहिरेण बृहत् संहितां याम् उक्तं यत् प्रकृतेरन्यत्वम् उत्पातः, अर्थात् प्रकृतेः स्वभावात् अन्यत्वं नाम वैपरीत्यम् इति। यत् किमपि भजते तदेव उत्पात इति संज्ञा भवति। एवं आपद उत्पात अनयोः पदयोः तत्र ग्रहणं क्रियते दृश्यते च। यदि अस्माभिः दृश्यते तर्हि किं भवति, अर्थात् प्रकृतिर्विपर्यास एव उत्पातः। प्रकृतौ यः विपर्यासः भवति तावत् प्रकृतौ यदन्तरम् अस्माभिः परिगृह्यते दृश्यते स्वाभाविकगत्या यद् विपरीतलक्षणं दृश्यते तदेव उत्पातसंज्ञको भवति इति। एवमेव प्राकृतिकापदप्रसङ्गे भेदद्वयं प्राप्यते। ज्योतिष समग्रेपि ज्योतिषशास्त्रे एकः तत्र उत्पातसंज्ञकः भवति, अपरः तु प्राकृतिकप्रलयः भवति। कुत्रचित् ग्रन्थेऽस्मिन् आचार्येण प्राकृतिकप्रलयस्य चर्चा कृता वर्तते, अन्यत्र तु अन्यस्य। इदानीं भवतां समक्षं प्राकृतिकोत्पात इत्यस्य चर्चा अस्माभिः क्रियते, यथा अस्माकं पाठ्यग्रन्थे निर्धारितः वर्तते। सिद्धान्त तत्त्वविवेकस्य तत्र आदौ आचार्येण बाष्पभूकम्पादीनां बृहत् चर्चा कृता वर्तते। तद्यथा ये केतवो अरिष्टफलप्रदः खेम्बुदाश्च भूकम्पैहास्ति लोके मारीमहाख्या कारकाप्रपाताद्यं सर्वमिथ्यं किल बाष्पतोत्र विरलावयवयवैर्बाष्पैर्मिश्रितैः सूर्यरश्मिभिः अधोवधः संस्थितैश्चित्रान् वर्णान् पश्यन्ति भूमिस्थः वाष्पैः साकं गन्धादिपरागा अपि भूमितः गच्छन्तूर्ध्वं ततश्चाग्नि प्रयोगादग्निशस्त्रवत् तारारूपः सुगोलाग्नि कणा भूमिं प्रयान्ति हिं तथा शैत्यप्रयोगेण वाष्पा एव घना घना
इतस्ततो वायुवशात् गच्छन्ति व्यति स्थितः पाषाणैः कठिना भूमिर्यत्र तत्र कुतो बलात् वाष्पनिः शरणात् कम्पः शब्दोऽयं सततं भुवि अत एवान्य भूमौ तु बिना अनायासात् कुतः किल वाष्पनिः शरणे तत्र कदाचित् रिष्टदोऽपि सः भूमिकम्पः पर्वतादौ सर्वदैवेति निर्णयः दुष्टदिष्टवशात् भूः तथा विषसम्बन्धितोत्रजे वाष्पानिर्देहलग्नास्तद्वशेन मरणं यतः। एवं सिद्धांत तत्व विवेके अस्माकं कमलाकरेण सम्यक्तया वाष्पवशात् भूमिकम्पवशात् अन्ये जे के च उत्पातादयः सन्ति तेषां स्वरूपं निर्दिष्टमस्ति। इदानीं ज्योतिषशास्त्रे भवन्तः पश्यन्तु निमित्तकारणानि एव वर्णितानि सन्ति। तत्र प्राकृतिकोत्पातकारणम् अधिकृत्य यदि विचारः अस्माभिः क्रियते चेत् भेदद्वयं प्राप्यते। तत्राद्यः यः भेदः यद्भेदं वर्तते तत्तु वर्तते अनिमित्तम्। तत्र अस्माभिः ज्योतिषशास्त्रे किमपि न प्राप्यते। अनिमित्तकारणे किमपि तादृशः उल्लेखः न वर्तते। परञ्च निमित्तकारणे तत्र भवन्तः पश्यन्तु त्रिविधं निमित्तकारणम् अस्माकं शास्त्रेषु निबद्धमिति। तत्राद्यं भवति दिव्यम् एव अर्थात् दिव्यं द्वितीयः यः आन्तरिक्षः यः तृतीयं निमित्तकारणं भवति तत् वर्तते भौमः। यदि एतस्य उपरि अस्माभिः आलेखमाध्यमेन चर्चा क्रियते चेत् दिव्योत्पाते तत्र कारणद्वयं भवति। ग्रहजनितकारणं दिव्योत्पातम् एवं च नक्षत्रजनितोत्पातम्। पुनश्च यदि नक्षत्राणाम् अध्ययनम् अस्माभिः कर्तुं शक्यते चेत् भिन्नानि कारणानि निर्दिष्टानि सन्ति। तत्राद्यः उल्का एवमेव निर्घातः परिवेशः इन्द्रधनुः गन्धर्वनगरं दिग्दाहः वातः मेघः प्रतिसूर्यादयः प्रमुखरूपेण शास्त्रेषु वर्णिताः सन्ति। अनेन प्रकारेण यदि अस्माभिः विचार्यते चेत् प्राकृतिकोत्पातकारणानि आलेखेऽस्मिन् प्रमुखतया वर्णितं वर्तते यथा भवद्भिः मया प्रदर्शितम्। इदानीं विशेषरूपेण निमित्तकारणम् अधिकृत्य यथा सिद्धान्तातिरिक्तेषु संहितादिषु यद् वैशिष्ट्यं वर्तते तेषां वैशिष्ट्यानां चर्चा मया क्रियते। बृहत्संहितायाम् आचार्यवराहमिहिरेण प्रतिपादितं यत् दिव्यान्तरिक्षभौमोत्पातः उपसर्गस्य संसूचकाः सन्ति। एवमत्र निम्नलिखितानां निमित्तकारणानि लक्षणानि वा प्राकृतिकोत्पाते प्रमुखरूपेण शास्त्रेषु उपलभ्यन्ते। तत्र दिव्योत्पातः पश्यन्तु तावत् किं नाम दिव्योत्पातः इति कीदृशं तस्य स्वरूपं भवति कुत्र दिव्योत्पातः भवति तथा तस्य प्रभावः कियत् कालं यावत् भवति किं च फलम् अस्माकं शास्त्रेषु प्रतिपादितं वर्तते एतत् समग्रम् अपि अत्र प्राप्यते। दिव्योत्पातः अर्थात् ग्रहर्ष वैकृतः दिव्योत्पातकोटौ वर्णिताः सन्ति। अर्थात् यदि ग्रहे कोऽपि विकारः दृश्यते ऋक्षेणां नक्षत्रे कोऽपि विकारः दृश्यते तदा दिव्योत्पातकोटौ एतेषां गणना अस्माभिः कर्तुं शक्यते। गर्गसंहितायाम् आचार्य गर्गेण उक्तं यत्र दिवि यत् स्वर्भानुकेतु नक्षत्र ग्रह तारार्कज चन्द्रजं चोत्पातं तत् दिव्यम् इति उच्यते। एवमेव अद्भुत सागरे प्रोक्तं वर्तते यत् दिव्यं बलवान् तीव्रफलं शीघ्रकारी च गेयम् एवमेव दिव्योत्पातस्य प्रभूत कनकान्न गोमहीदानैः प्रशमनमपि शास्त्रान्तरे प्रतिपादितं वर्तते। प्रसंगेऽस्मिन् भट्टोत्पलेन प्रोक्तं यत् दिवि भवः दिव्यः
अर्थात ग्रहाणाम आदित्यादीनां वृक्षाणाम अश्विनादीनां च जदवैकृतं तत् दिव्योत्पात संज्ञकं भवति। यदि अस्माभिः आशयः गृह्यते चेत् भवति यत्र राहु केतु सूर्य चंद्र एवं च भौम बुध गुरु शुक्र शनीनां पंचताराणां नक्षत्राणां च विकारः स दिव्योत्पात संज्ञकः भवति। आचार्य भट्टोत्पलेन प्रोक्तं यत् अष्टौ देवा उत्पातस्य संसूचकाः सन्ति। एतैः देवैः अष्टौ विषयाः प्रभाविताः भवन्ति। यथा भवन्तः पश्यन्तु अत्र आलेखेऽस्मिन्, यदि भूमौ कोऽपि दोषः सञ्जायते तदा किं भवति? नगरं प्रभावयति। यदि चन्द्रतः चन्द्रमसे किमपि वैकृतं भवति तदा स्वामिः स्वयमेव तस्य फलं भोङ्कते तावत्। यदि वायुतः विचार्यते तदा वाहनसुखं दुःखं वा लभते। सूर्यतः किं प्रभावयति तावत्? पुत्रं प्रभावयति। अग्नितः कोशं प्रभावयति। अनेन प्रकारेण आकाशात् पुरोहितः वायुतः वाहनादीनां समन्वयः आचार्यैः कृतं वर्तते। चित्रविचन्द्रौ प्रत्यक्षौ अन्ये तेजो भूखम्भुवातेभ्यः समुत्पन्ना पंच ताराग्रहाः सन्ति। अन्ये राहुकेतु नक्षत्राणि च यजमान भृत्योः सूचकाः सन्ति। एवं अत्र प्रत्यक्षरूपेण फलमपि प्रतिपादितं वर्तते। इदानीं भवतां समक्षं तावत् आन्तरिक्षोत्पाताः ये सन्तु तेषां स्वरूपम् उपस्थापयामि। अन्तरिक्षे भवः आन्तरिक्षः, तत्सम्बन्धितोत्पातः अन्तरिक्षोत्पातः इति सारल्येन अर्थः तावत् निष्पद्यते। आचार्य वराहमिहिरेण उद्घोषितं यत् उल्का निर्घात पवन परिवेशः गन्धर्व पुर पुरन्दर चापादि भवोत्पातम् आन्तरिक्षमिति। उल्कापातो दिशामदाहः परिवेशस्तथैव च गन्धर्व नगरं चैव वृष्टिश्च विकृतिस्तुता। एवमादीनि लोकेऽस्मिन् आन्तरिक्षं विनिर्दिशेत्। एवमेव आन्तरिक्षोत्पातस्य फलपरिपाकविषये यत् प्रतिपादितम् आचार्य भट्टोत्पलेन संहितायां, तत्र वर्तते नाभसं मध्यफलदं मध्यकालफलप्रदम्। अर्थात नाभस इत्युक्तम् अर्थात नभसि भवः नाभसः, और जस्यार्थः आकाशः एव अस्माभिः गृह्यते। अर्थात उत्पातत्रयस्य स्वरूपं यदि अस्माभिः निरूप्यते एकस्मिन् गोलात्मके ब्रह्माण्डे, तदा एवं भवितुं शक्नोति। सर्वप्रथमं भवन्तः पश्यन्तु, ब्रह्माण्डमध्ये परिधिर् जठरे वर्तते इयं पृथ्वी। अस्मिन् अखिल ब्रह्माण्डे जठरे या विद्यमानो इयं भूमिः वर्तते। भूमौ किं भवति तावत् भूकम्पः समायाति। भौमोत्पातः अर्थात भूमिना समुत्पन्नः यः विकारः, भूमौ यद् विकारः आगच्छति, भूमौ यद् उत्पातलक्षणं वा अस्माभिः दृश्यन्ते, स तावत् भवति किमिति? भौमोत्पातः। एवं च इतोपरि तावत् अन्तरिक्षोत्पातः भवति। तत्र किं भवति? भूमितः आरभ्य ग्रहकक्षयोर्मध्ये यः विद्यमानः आकाशः तस्य नाम अंतरिक्षः इति। तत्र आन्तरिक्षोत्पातः प्रजायते। तत्र किं भवति? तत्रैव वायुः प्रचलति। यदि वायुमध्ये कोऽपि विकारः समायाति तदा आन्तरिक्षोत्पातकोटौ एतस्य ग्रहणम् अस्माभिः कर्तुं शक्यते। यदि उल्कायां कोऽपि दोषः दृश्यते, निर्घाते किमपि वैशिष्ट्यं परिलक्ष्यते, परिवेशस्य सन्दर्शनं यदा क्रियते, कस्यां दिशायां यदि दिशां दाहः दृश्यते तदा तस्य फलं किं भवति इति, कियत् कालं यावत् तस्य फलस्य उपलब्धिर्भवति इति, एतादृशानां समेषामपि विषयाणां ज्ञानम् अस्माभिः आन्तरिक्षोत्पाते कर्तुं शक्यते। यः तृतीयः भवति स तु भवति दिव्योत्पातः। तत्र दिवि अर्थात् आन्तरिक्षोत्पातात् ऊर्ध्वं
जद वैशिष्ट्यं वर्तते जह वा विकार अस्माभिः प्राप्यते जदुत्पातलक्षणं वा अस्माभिः परिगण्यते तद दिव्योत्पात संज्ञको भवति। अर्थात नवग्रहेषु यदि कस्मिंश्चित् अपि ग्रहविमण्डले किमपि अन्तरं भवति, किमपि तादृशं प्रभूत वैपरीत्य लक्षणं दृश्यते, तेषां गमनागमने कोऽपि दोषः वा दृश्यते, तदा एवमेव भवति। एवंच यदि नक्षत्राणाम् अर्थात नक्षत्रे कोऽपि विकारः दृश्यते, किमपि वा वैशिष्ट्यं तथाविधं यस्य फलं तथाविधं समुचितं न भवति तद्दृश्यते, तथैव तदा तस्य फलम् अनेनैव प्रकारेण कर्तुं शक्यते। यदि अग्रे अस्माभिः विचार्यते तर्हि एवम् उत्पद्यते यत् अत्र आधुनिकप्राचीनयोः मतानुसारेण विचारः यदि क्रियते तदा भूमिं परितः यः वैकृतं तद् भौमोत्पात एवम्। अर्थात भूवायुं यावत् यत् वैकृतं तदान्तरिक्षोत्पातम् एवम् अग्रे ग्रहनक्षत्रकृतं वैकृतं दिव्यम् इति सारल्येन सारांशरूपेण वा वक्तुं शक्यते। इदानीं पश्यन्तु तावत् उल्कादीनां गन्धर्वनगरादीनां यत् फलं भवति एतस्य चर्चापि अस्माकं शास्त्रे बहु विस्तृतरूपेण कृतं वर्तते। अस्मिन् आलेखे भवतां पुरस्ताद् मया यदुपस्थाप्यते तत्तु फलं वर्तते। प्रतिसूर्यस्य किं फलं भवति, परिवेशस्य किं फलं भवति, इन्द्रधनुः किं फलं भवति, एवं परिपाककालः कियत् वर्तते, लक्षणानि कीदृशानि वा सन्ति, अथवा कं लक्षणम् अधिकृत्य कीदृशं फलं तत्र अस्माभिः योजनीयम्, एतस्याः चर्चा अस्माभिः क्रियते। तत्र आन्तरिक्षोत्पात शान्ति विषये प्राप्यते। तत्र अद्भुतसागरे आन्तरिक्षाण्यरिष्टानि व्यावर्तन्ते कथञ्चन व्रत होमोपवासैश्च दानैः स्वस्त्ययनैस्तथा। अर्थात अंतरिक्षोत्पद्रवाः देवाः, अंतरिक्षोत्पद्रवाः ये सन्ति ते देवान् प्रभावयन्ति। एतादृशं वर्णनम् अद्भुतसागरेऽपि प्राप्यते। पश्यन्तु तावत् प्रतिसूर्यस्य यत् फलं भवति, परिवेशस्य, आकाशस्य, एतादृशानां समेषाम् इन्द्रधन्वादीनां गन्धर्वनगरादीनां वा फलम् अस्माकं शास्त्रे विस्तृतरूपेण वस्तुतः संहितायां प्रतिपादितं वर्तते। पश्यन्तु तावत् उल्कायाः प्रभावः 5-10 दिनं यावत् भवति। कीदृशानि तत्र लक्षणानि उल्कायाः भवन्ति? अम्बरमध्याद् बहवः उल्काः भ्रमन्ति। एतद् वस्तुतः सुफलं भवति। अनेन प्रकारेण एतस्य किं फलं भवति? तावत् राष्ट्रनाशः भवति। अर्थात् यत्र दृश्यन्ते एते सर्वेपि उल्कादयः एतस्मिन् स्वरूपे, तदा तस्य राष्ट्रस्य नाशः विनाशो वा भवितुं शक्नोति। एवं यदि चन्द्रार्कौ संस्पृशति विस्तृता देवप्रतिमासु वा पतति उल्का, तदा भूमौ कंपनं प्रजायते। यदि देवप्रतिमासु पतति तदा राष्ट्रस्य विनाशः भवति। नक्षत्रजनित वैशिष्ट्यम् अधिकृत्य यदि अस्माभिः विचारः क्रियते चेत् किं भवति? तस्य परिपाककालः अपि 5-10 दिनं यावत् भवति। यदा अंगारकं निहत्य निपतन्ति तदा अग्निभयं भवति। अनेन प्रकारेण अशनिम् अधिकृत्य यदि फलं विचार्यते चेत् 45 दिनं यावत् एतस्य प्रभावः जगति प्रत्यक्षतया एतस्य ज्ञानं कर्तुं शक्यते। कीदृशं भवति अशनि? यदि रक्तवर्णा भवति तदा सस्यविघातिनी भवति। यदि गोष्ठेषु पतति अशनि तदा कृषकाणां कृते पीडावहः भवति। एवमेव विद्युत् फलं यथा भवद्भिः प्रतिदिनं वर्षा ऋतुषु दृश्यते, एतत् स्वरूपं तत्र किं भवति? विद्युत् फलं 6 दिनपर्यन्तं यावत् अवश्यमेव अस्माभिः दृश्यते। यदि शनिर्घाता महास्वनः विद्युत् दृश्यते तदा राष्ट्रनाशः भवति। यदि तारा भवति तर्हि 6 दिनं यावत् तस्य प्रभावोऽपि अस्माभिः परिलक्ष्यते। यदि दिवायां पतति
कापितारा तर्हि राजनाशः भवति, मध्याह्ने चार्धरात्रे वा पतति तदा दुर्भिक्षः प्रजायते। अनेन क्रमेण वातम् अधिकृत्य तावत् बहुविचारः कृतः वर्तते। कीदृशः वायुः प्रचलति, तदा केन प्रकारेण तस्य संरक्षणं कर्तव्यं, विविधलक्षणानि वायोः मेघनाशकस्य च प्रोक्तानि सन्ति। त्र्यधिकश्चानिलचण्डः भवति, तस्य प्रभावोऽपि देशे अशुभकारको भवति। निर्घातस्य प्रभावोऽपि तथैव भवति। यां दिशं साभिगच्छेत् तु निर्घातो भैरवस्वनः, तद्दिश्यान् हन्ति देशांश्च सर्वं दिक्प्रभवं च यत्। अनेन दिग्दाहस्य फलमपि अस्माकं शास्त्रे प्रतिपादितं वर्तते, येषां चर्चा आचार्यपराशरेण वराहमिहिरेण गर्गेण च बहु विस्तृतरूपेण कृतं वर्तते। अत्र भवतां समक्षं तावत् भौमोत्पातस्य यद्वैशिष्ट्यं वर्तते तत्सर्वमपि उपस्थापयामि। अयि भो छात्राः मित्राणिश्च, इदानीं चराणां वस्तूनां स्थैर्यं, स्थिराणां चरत्वं, तद् उद्भवं तद्भौमोत्पातसंज्ञकं भवति। एवमत्र भूमौ भवा भौमा इत्यपि निष्पद्यते। प्रसङ्गेऽस्मिन् विष्णुधर्मोत्तरपुराणे प्राप्यते यत् चर स्थिर भवो भौमो, भूकंपश्चापि भूमिजः, जलाशयानां वैकृत्यं भौमं तदपि कीर्तितं। स्पष्टतया परिलक्ष्यते यत् चरे स्थिरे वा यद् वैकृत्यम् अस्माभिः परिदृश्यते, भूकंपः वा भवति, भूमिजानां किमपि वैकृत्यं वा दृश्यते, जलाशयानां वैकृत्यं वा दृश्यते, तदा भौमोत्पातसंज्ञकं भवति। एवमत्र यदि अस्माभिः एतस्य उपरि बृहत्तया चर्चा क्रियते चेत् भूमौ यत्किमपि स्थावरजङ्गमैः उत्पातम् उत्पद्यते तत् भौमोत्पातसंज्ञकं भवति, निर्दिष्टमिति। भौमोत्पातविषये प्राप्यते भूप्रभवा उत्पातः राज्ञः कृते महत्कालीन फलं दिशति। एवं च अस्य फलमपि अल्पं भवति। भौमोत्पातं शान्तिहतं नाशम् उपगच्छति, येन प्रकारेण दिव्यान्तरिक्षयोः फलं भवति। अत्र यस्मिन् यस्याधिकारः तत्रोक्तं तस्यैव शुभाशुभसूचकम्। एवमत्र कानिचित् भौमोत्पातसूचकलक्षणानि उपस्थाप्यन्ते। अत्र पश्यन्तु तावत् अस्मिन् चक्रे कीदृशं स्वरूपं वर्तते। देवमूर्तौ यदा कोऽपि विकारः समागच्छति तदा किं प्रभावयति, देशान् प्रभावयति। कीदृशानि तत्र लक्षणानि उत्पद्यन्ते, अनिमित्तभंग चलन स्वेदाश्रुपात जल्पनाद्यानि। अर्थात अश्रुपातः यदि देवमूर्तौ भवति, देवमूर्तौ यः अंगः निर्धारितः वर्तते, तेषु अंगेषु कोऽपि विकारः यदि उत्पद्यते चेत् इदं यद् वैकृतं वर्तते तदपि अस्माभिः परिगणितं वर्तते। तेषां फलानि कीदृशानि भवति, नरेश देवानां च नाशः भवति। यः खलु नरेशः भवति, यः राजा भवति, तस्य नाशो भवति। अस्य फलं कियत् कालं यावत् अस्माभिः दृश्यते, 8 मासं यावत् एतस्य प्रभावं स्पष्टतया परिलक्ष्यते। यदि जले कोऽपि भवति विकारः तदा किं भवति, नगरीषु एतस्य प्रभावः भवति, अनिमित्त जलं भवति, वह्नेः भयं च समुत्पद्यते। यदि मांसे कोऽपि दोषः भवति, आयुधे कोऽपि दोषः भवति, वृक्षेषु वा कोऽपि दोषः भवति, वैकृतं वा उत्पद्यते, तदा द्रव्यनाशादयः भवति। तेषां 10 मासं यावत् प्रभावम् अस्माभिः परिलक्ष्यते। सस्येषु प्रभावः कीदृशः भवति, वैकृतं यदि भवति तर्हि क्षेत्रं प्रभावयति, अतिवृद्धिः भवति वा अनावृद्धिः वा भवति तर्हि राज्यपरिवर्तितं भवति, तस्य फलं 10 मासपर्यन्तं यावत् भवति। एवमेव पुष्पादीनां, घृतादीनां, नदीनां, पशूनां, ऋतूनां, भूकंपादीनां च फलं पृथक् पृथक् शास्त्रेषु प्रतिपादितं वर्तते।
यदि सामयिकलक्षणं भवद्भिः प्राकृतिकोत्पातस्य दृश्यते चेत् किं भवति? अर्थात् पाखण्डानां नास्तिकानां च भक्तः साध्वाचार प्रोञ्झितः क्रोधशीलः ईर्ष्युः क्रूरो विग्रहासक्तचेता यस्मिन् राजा तस्य देहस्य नाशः एवं अस्माकं वराहमिहिरेण बृहत् संहितायां प्रतिपादितम् अस्ति। अर्थात उन्मत्तानां जयागाथः शिशूनां यच्च भाषितं स्त्रियो यच्च प्रभासन्ते तस्य नास्ति व्यतिक्रमः। अर्थात एतेषां व्यतिक्रमः कदापि न कर्तव्यः। यदि अस्माभिः व्यतिक्रमः क्रियते चेत् उत्पातलक्षणमेव प्रभवति। इदम् उत्पातलक्षणमेव स्पष्टतया परिगणितं वर्तते अस्माकं शास्त्रेषु। इदानीं भवतां समक्षं यद् वैशिष्ट्यं वर्तते उत्पातस्य सारल्येन तस्य दिव्यं स्वरूपं मया उपस्थाप्यते। पश्यन्तु तावत् तस्मिन् चक्रे स्थानं किं भवति? तत्र दिव्यम् इदं भूमण्डलगतं भवति, आन्तरिक्षोत्पातः देशगतं भवति। जः भौमोत्पातः स तु एकदेशम् इति, अर्थात् यत्र एतस्य प्रभावः अस्माभिः दृश्यते तत्रैव एतस्य फलस्य उपलब्धिः तावत् भवति। पश्यन्तु तावत् फलदृष्ट्या कीदृशं त्रयाणां दिव्यान्तरिक्षभौमानां विभाजनं केन प्रकारेण भवति? फलमिति दिव्यफलं भवति। कुत्र भवति? तर्हि दिव्ये भवति। आन्तरिक्षे प्रभावे कदा फलं भवति? मध्यफलं भवति। भौमे कीदृशं फलं भवति? अल्पफलं भवति। यदि फलपरिपाकस्य कालः अस्माभिः दृश्यते चेत् किं भवति? दिव्ये शीघ्रेण फलं प्राप्यते अस्माभिः। आन्तरिक्षोत्पातस्य फलं मध्यकालेन प्राप्यते। एवं च भौमोत्पातस्य यद् फलं वर्तते स तु चिरकालेन प्राप्यते। यथा शान्त्यापि न स समुपैति। कः? तावत् दिव्योत्पातः। मुदिता यः भवति, प्रसन्नः यः भवति तावत् मृदुता क्षरति, शान्त्याभिहितम् इत्यादिना एतस्य गणना अस्माभिः क्रियते। यदि परिपाककालः अस्माभिः दृश्यते सारल्येन तर्हि प्राप्यते यत् दिव्योत्पातं वर्षं यावत् प्रभावयति। एवं च एतस्य प्रभावस्य गणना वर्षं यावत् अस्माभिः कर्तुं शक्यते। एवं च षड्मासां यावत् अन्तरिक्षोत्पातस्य लक्षणं वैकृतफलं वा अस्माभिः परिगणितुं शक्यते। एवं च सप्तरात्रं यावत् भौमोत्पातस्य फलम् अस्माभिः दृश्यते। यथा भूकम्पादयः भवति, यदि अद्यैव भूकम्पः जायते तर्हि सप्तरात्रं यावत् अवश्यमेव यत्किमपि शुभाशुभं फलं शास्त्रे सुनिर्दिष्टमिति तस्य फलं भवति इति। इदानीं दिव्यान्तरिक्षभौमवशात् यानि 8 विशेषक्षेत्राणि सन्ति तेषां चर्चा अपि आवश्यकं मत्वा मया उपस्थाप्यते। तावत् किं भवति? राजा, राजपुत्रः, राज्ञी, कोशः, लोकः, नगरं, पुरोहितः, वाहनानि च मुख्यरूपेण 8 विशेषक्षेत्राणि सन्ति, येषाम् उपरि विशेषरूपेण प्रभावः उत्पातानां भवत्येव। प्रसङ्गेऽस्मिन् बहवः ग्रन्थाः सन्ति। यथा कमलाकराचार्येण प्रतिपादितं स तु साररूपेण वर्तते। तेषां चर्चा बहुष्वपि ग्रन्थेषु प्रतिपादितं वर्तते, अस्माभिः प्राप्यते च। यथा अद्भुतसागरे, बृहद्दैवज्ञरञ्जने, बृहत्संहितायां बहूनि लक्षणानि आपदकारकाणि सन्ति। रोहिणीसकटभेदात् किं भवति, सङ्क्रान्तिकालात् किं भवति, अन्ये बहवः उपद्रवाः तत्र बहुषु विषयेषु सम्बद्धाः सन्ति, येषां ज्ञानं सूर्यनक्षत्रवशात्, ग्रस्तोदयास्तवशात्, वक्रादिस्थितिवशात् प्राकृतिकोत्पादौ लक्षणानि सफलानि वर्णितानि सन्ति। ततः एव अस्माभिः एतेषां विषयाणां चर्चा कर्तुं शक्यते, एतेषां सङ्ग्रहः वा कर्तुं शक्यते। इदानीं भवतां समक्षं तावत् मया यः खलु सारांशिका अस्माभिः विचार्यते यस्य पाठस्य प्राकृतिकोत्पातस्य, तर्हि
मुख्यरूपेण अयं निष्कर्षः निष्पद्यते, इयं सारांशिका वा निष्पद्यते यत् प्राकृतिकोत्पातज्ञानप्रविधिः ज्योतिषशास्त्रीया या परंपरा सा अतीव प्राचीनतमः वर्तते, अतीव प्राचीनः वर्तते। एषा विधिः एष विधिः एषा परंपरा वा ग्रहमाध्यमेन उत्पातस्य ज्ञानं सारल्येन अस्माभिः कर्तुं शक्यते। इयं परंपरा बहुकालावधि पूर्वतः एव प्रसृता वर्तते। न केवलं सिद्धान्तग्रन्थेषु अपि च संहिताग्रन्थेषु बहुलक्षणानि उत्पातसंज्ञकानि उत्पातलक्षणसंयुतानि वा सन्ति। ज्योतिषशास्त्रे प्राकृतिकोत्पातसम्बन्धितानां बहूनां विषयाणां संग्रहः वर्तते, यत्र अन्वेषणः अस्माभिः करणीयः। यत् प्राकृतिकापदौ किं किं कारणं भवति, कानि कानि च प्रमुखकारणानि, कानि च लक्षणानि सन्ति, एतेषां सर्वेषामपि ज्ञानं सारल्येन अस्माभिः कर्तुं शक्यते। ज्योतिषशास्त्रे प्राकृतिकोत्पातसम्बन्धितानां सफलं सावधिसूचकं प्राकृतिकोत्पातलक्षणं ज्ञानम् अनेन पाठेन अस्माभिः सम्यक्तया कर्तुं शक्यते। अनेन प्रकारेण अस्य पाठस्य यद् वैशिष्ट्यम् आसीत् तत्तु मया भवतां समक्षम् उपस्थापितम्। इदानीं विरम्यते।